Hello friends, welcome to Sri Channel. Today we are going to chant the Vishnu Darshanam Parayanam. Daily we will chant this at exactly 5:30 to 6 o'clock. Let us start to chant this Vishnu Darshanam Parayanam. Hari Om. Madaram Vishnam Shrivaram Chaturbhujam Prasannavanam Jayet Sarvagyam Shantir Yasyattavitavrittata Parisatta Pariskaram Yajnanam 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 Sasyenam Namashriye Vyasam Vishyanam Karam Satye Vatramakalmasam Varasarati Dhammande Sudhasam Nabhurdiyam Vyasaya Vishnurupaya Vyasarupaya Vishnue Namai Brahmanadeva Vasishtaya Namo Namah अधिकाराय सिद्धाय नित्याय परमात्मने तदेकरूपरूपाय विष्णवे सर्वविष्णवे तस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे परमविष्णवे ॐ नमो विष्णवे परमविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि जन्मनः ऋजुशिरसान्तरणं मुनिरेभ्यः प्रभाषते युधिष्ठिर उवाच तदेकं तेलकं लोके भिन्नातेलं परायणं सुगन्धत्वं लभतं च कार्तिकेयानां सर्वधर्माणां भवदप्रमादः किञ्चमन्मुच्यते तद्दर्शनसंसारबन्धनात् श्रीविष्णु उवाच जगन्मोहं देवदेवमनन्तं पुरुषोत्तमं सुवर्णान्तकर्षेण वृद्धश्रवतोजितः नित्यं भक्त्याभूषणीयं ज्ञानेन सुवर्णमश्यं च धर्मानस्येव च अनादिरं विष्णुं सर्वलोकमहेश्वरं लोकादित्यं समन्वित्यं सर्वऋक्कार्यो हवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाष्ठं शवेन सेनरसदा परमं महस्ये च परमं महत्तपः परमं महाब्रह्म परमं परायणं पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां योगिपितः यतस्सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव गच्छते तस्य लोकप्रदानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रमे शिववाकव्यापकम् यानि नामानि मौनानि विद्यादानि वदात्मनः ऋषिभिर्परीतानि तानि पश्यामि भूतये विशन्नाम्ना सर्वस्वं सेवयज्ञासोनाम्निः तन्नो निष्ठितरा देवो भगवान् देवकी सुतः अमृतास्तोत्रमोऽपीयं सत्यदेवकी नन्दनः श्रामावृयन्तस्य सातिर्देवनिमित्ते कृष्णं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदेव्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीकृष्णादिव्यसहस्रनाम सहस्रमहामन्त्रस्य श्रीदेवव्यासभगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमराचोतो वानद्विवेदं देवकीनन्दनसृष्टे शक्तिः रूपवक्षोभनो देवी परमोऽन्तः सङ्गपुण्डकीलक्रीतिकीलहं शान्तगङ्गारायत्तं रत्नाङ्गपाणिरक्षोभिनेत्रं किशानाशानमुत्सामेतिकवशं कानन्दं परब्रह्मयोगियोनि कृष्णदर्शनकाले विपन्नः श्रीविश्वरूपदेव्याणं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम नियतः दानं श्रीयोगन्धप्रदेशे सुमणिवरसैकते मौलिकानां मालाकीर्तासनस्स्फटितवरदे मूर्ते वन्दितान्तः शुभ्रैरप्रैरप्रैर्वडिविद्ये मुक्तपीयूषविश्वैः आनन्देन पुनीयादिरतरावस्तमाने मुकुन्दः पूर्वादयक्षिणाभिर्चन्द्रसूर्यचनेत्रे कर्णाभाषा शिरोधूमोदितगणोऽस्य वास्तेयमत्तिकी अन्तस्तं यस्य विश्वं सुवर्णगणगौरायन्ते प्रदित्यैः चित्रं नम्रं विदेतं त्रिभुवनोपशनं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय साकारं बुधशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसरस्वमेवर्णं सुलाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्वान् रम्यं वन्दे विष्णुपादानं सर्व
सर्वलोकेकनाथं मेघश्यामं दीर्घकोशेरवासं जीवच्चामं कौस्तुभोद्भासिताङ्गं पुण्यो वेदं पुण्डरीकायवासं विष्णुं वन्दे सर्वलोकेकनाथं नमः समस्तभूतानाम् आदिभूताय भूपते अनेकरूपरूपाय विष्णवे सर्वजिष्णवे शङ्खचक्रं जगदीलकुण्डलं सलीलवक्त्रं सरसीलेक्षणं हारवत्सत्सरसौदिकौशलं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमाबुधश्याममायदाक्षमणं कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गिरवक्षसं रुक्मणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम् विश्वेश्वराय नमः विष्णुं विष्णुरसत्कार भूतभव्यभवद्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी चेक्षुश्रोत्र एव च योगो योगविदानेता प्रधानपुरुषेश्वरः नारसिंहो पुरुषेश्वान् वेदः पुरुषोत्तमः सर्वसिद्धिस्थानोर्भूतानीन्द्रव्ययः सम्भवो भावनो भक्ता प्रभरप्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महात्मनः दाता विधातादार्दुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो महाप्रभुः हिरण्यवर्मा मधुस्वष्टा सविष्टः ध्रुवः अग्राजः शाश्वतः कृष्णो लोकिताक्षप्रदर्शनः भूतदुःखितोत्तानं पवित्रं मङ्गलं परम् ईशानप्राणो देशस्थे च प्रजापतिः हिरण्यगर्भो भूगर्भो बालको वरसूदनः ईश्वरो विक्रमी नेदादि विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञपितरात्मवान् सुरेशः शरणं सर्व विश्वरेता प्रजापतः अवसंवत्सरो व्यालः सर्वेः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाविदच्युतः विशालगुरुगणमेयात्मा सर्वयोगविदिच्युतः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघपुण्डरीकाक्षो जगन्मा जागृतिः रुद्रो वीररागप्रोष्ठयोगेश्वराः अमृतः शाश्वतस्थानो वरारोगो महातपाः सर्वदः सर्वविद्वानो विश्वक्सेना जनार्दनः वेदो वेदविदज्ञो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुर्भुजः राजष्णो बोधनं बोद्धा सविष्णो जगदाभितः अनघो वियोजेता विश्वयोगे पुनर्वसुः उपेन्द्रो ब्राह्मणस्तांसो तमोऽस्तुतिः अधीनसङ्ग्रहः सर्गो लिङ्गात्मा नियमो यमः महेन्द्रो वेदसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महागतिः अनिर्देशो श्रीमान् समे आत्मा महाकृतिः महेश्वासो महीवर्ता श्रीनिवासः सदाङ्गतिः अनितीतमनोहंसः सुवर्णो विजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभप्रजापतिः संजीवांसितः अजो दुर्गमस्ताविशुदात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यमेन्द्रसमाक्रमः निमिषः सर्पे वाचस्पतिरुदार्यैः अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्रातः सहस्रपात् आवर्तनो निवृत्तात्मा संवर्धनः संवत्सरोदनीधरणोदनीधरः सुप्रसादप्रसन्नात्मा विश्वभक्तिश्वभक्तुः सत्कर्ता सत्यदस्सादं जगन्नारायणो नरः असङ्गेयो प्रणेयात्मा विशिष्टशिष्टच्युतिः सिद्धार्थसिद्धिसङ्कल्पसिद्धिदः सिद्धिसाधनः विशदर्वा विशोदरः वर्तनो वर्तमानस्य विविधस्थितिसागरः दुर्गरो महेन्द्रो वसुदो वसुभो जगद्रूपस्य विविष्टप्रकाशनः भोजस्तेजो निरितरः विश्वात्मा प्रभावनः रुद्रसन्ताष्टरो मन्त्रसंस्कृतं तुतिः भगवानो चतुर्बिन्दुसुरेश्वरः औषधं जगदत्सेतु जन्मोत्माक्रमः भूतभव्यपवन्नाथ पवनः पावनो नलः
कामः कामहृत्कान्तः कामः कामप्रदप्रजुः विद्याविद्यावक्तोऽनेकमायो महासनः अदृश्यो वित्तरूपस्य विघ्नं च दिव्य इष्टो विशिष्टदृष्टेश्च सुगन्धी नविशो वृषः क्रोधः क्रोधकृत्कर्ता विष्णुर्महीधरः प्रतिदप्राणप्राणदप्राणः प्रतिष्ठितः अन्धधरोदर्यो वरदो वायुवागणः आदिदेवो महादेवः पुरन्दरः सूरसौरिजनेश्वरः अनुकूलः सदा भर्ता गोविन्दः पद्मनाभो अरविन्दाक्ष पद्मकर्मशरीरवृत् महर्षिवत्त्मा महेन्द्रो समयज्ञो हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विधर्मा गोर्वेदोद्दामोदरः सवः रामायो महोत्सवः कारणं कारणं कर्ता जगत्कारणो गुरुः यस्यायो जगत्तानुसन्तानिसानुभूतिः परिदीप्तनपुष्टपुष्टपुष्टसुरेशनः रामो विरामो वरदो मार्गो नेयो नियोनयः वीरशक्तिमतां तेष्ठो धर्मो दर्शनः वैकुण्ठपुरुषप्राणप्राणदप्रणदक्षुः हिरण्यगर्भो गर्भो वाग्दो राहिरोचितः उग्रशंवत्सरो विश्रामो विशरक्षिणः विशालस्थानस्थानप्रमाणं बीजमव्ययम् नतो नतो महाकोशो महाभोगो महातगः अनिर्मीनसविष्टो गो धर्मयोगो महागणः नक्षत्रनेमि नक्षत्री चमकश्यामसमीरणः यज्ञो महायज्ञः सर्वजन्मदाङ्गतिः सर्वज्ञानमुत्तमम् सुगृहसुगृहसौख्यसो विश्वजसुगृहे मनोहरविजयमानव्याकरणः पापनसौहात्मीनैकात्मानैकतन्मरुभे अक्षरोऽक्षरोऽक्षीयगणगर्भोदयिष्ठः धर्मविद्धर्मविद्धर्मी सर्वधर्मक्षरम् अभिज्ञाता दर्शनांशो विदादातुलक्षणः भगवद्गीते संवत्सरो सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवसुतगुरुः उत्तरो गोपितुर्गोप्ता ज्ञानसमयपुरातनः शरीरभूतभूतोक्ता पतिञ्जाभूतदक्षिणः सोमकान्तपुरुषोत्तमः विनियो येषस्यगन्धो नाथास्कृताङ्गताङ्गतिः जीवो विनयदाताक्षी मुकुन्दविक्रमः अम्भो निगिरनन्दात्मा महोदयि स्वयंवरः अजो महास्य स्वाहाभ्योर्विदामित्रप्रमोदनः आनन्दोऽनन्दमोऽनन्दः सत्यधर्मादिविक्रमः महर्षिकविराचार्य कृतज्ञोमेकनीपतिः त्रिपदच्छीदशास्त्रक्षो महाकृन्दप्रदाङ्गतिः महावरागो गोविन्दः श्रीनकनकाम्पतिः मुख्यकविराकरणो भूतचक्रधराकरः वेदासाङ्गो जगत्कृष्णो जगत्संरक्षणेश्वरः वर्णो वर्णो वृक्षो वृषाक्षो महामनाः भगवान् भगवानङ्गी फलमालीहरः आदित्यो ज्योतिरादित्यः सविष्णुर्विसत्यमः कर्माकण्डवर्षुद्धारुभाविनस्पृहः जगत्सर्वविश्वायो वाचस्पतिदेवो निधः भुजामातामगस्वामिनिर्वाणं वेशनं वृषः कन्यासविष्टमन्दान्दो निष्ठागान्धिकरायणम् सुखां दर्शान्ति दर्शित्वा पुनर्पुरणेशयः गोविदो गोविदोर्भक्ता वृषभाक्षो वृषप्रियः अनिवर्तिमर्चात्मा संक्षेपार्थेन मृत्युवः श्रीवज्रवत्ता श्रीवास श्रीवरी श्रीमदान्तरः श्रीवास श्रीविभागः श्रीधरश्रेय श्रीमान् लोकश्रेयाश्रयः स्वच्छसङ्घर्षदानन्दो नञ्जे ज्योतिर्गणेश्वरः पुरात्मां जयात्मा सत्तीति संशयः वीरशास्त्रजस्सोरवीरशास्त्रजस्सरः भूषयो भूषणो भूतिर्विशो प्रशोभनातनः अक्षिस्मारचिरकुम्भो सुतात्मा शोधनः अधियुग्धो प्रीतिरकप्रज्ञो विपविक्रमः कालनेमि घातीरसौरी शोभजनेश्वरः लोकात्मा त्रिलोकेश केशवत्रेशनाभरि कामदेव कामबालः कामी काम्यप्रियात्मः
अनिकेश गुरुविष्णु देवो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म ब्रह्मा ब्रह्म ब्रह्मसुरजनः ब्रह्मणे ब्राह्मणो ब्रह्मी ब्रह्मणो ब्राह्मणप्रियः महाब्रह्मो महाकर्मा महातेजो महोबलः महारुद्रमहायज्ञो महायज्ञो महाप्रियस्तोत्रं सुधिस्सोतानः प्रियः पूर्णपूर्णैरा पुण्यपुण्यकीर्तिर्नामयः नमो देवसीतगरो वसुरेदो वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुनामिः सत्करी सत्करी सत्ता सत्पूरी सत्परायणः सूर्यसेनो यश्चेष्ट सन्निवासक्रियाणः भूतावासो वासुदेवो सर्वाणो नमः जन्मकामत्पदो दुर्गो दुर्गलोकमराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिः सदा नमः एकोनैकसनत्पत्तिं नित्यं पदममुत्तमं लोकबन्धो लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमाङ्गो समासङ्गिताङ्गभिः वीणाकृष्णशून्यो विलापीकजगद्गदः मानीमानदो मान्यो लोकस्वामी त्रिलोककृते श्रीरामेरजोधन्यो सत्यमेकाधराधरः तेजो विजयः सर्वसंख्याग्रहः रुद्रमोनिग्रहोणिग्रहोणिकशम्भोनाथः चतुर्मूर्तिं चतुर्बाहु चतुर्भुज चतुर्गतिः चतुरात्मा चतुर्बाहुर्वेदवेदवादे समामृतान्मृतात्मा जयोदरविक्रमः जलमोदर्गमोदर्गोदरावासोदरारिगा शुभाङ्गो लोकचारणजस्वन्नित्यन्तरब्रह्मा इन्द्रकर्मा महाकर्मा विद्वत्तमो वीकवय पुण्यस्वनकीर्तनः उद्गारणो विदुपिका पुण्योदकपुनासनः वीरमारचनक्षण्यो जीवनपरिरक्षः अनन्तरूपो नन्दस्ति गिरमन्यभ्यावः चल्लेचे कबीरात्मा विदेशोऽस्यादिशोभितः अनादिपूर्वो लक्ष्मी सुरेणो विघ्नान्दः जनोयन जन्मादि भीमो भीमपराक्रमः आदारणं योदाता पुष्पासप्रदानः ऊर्ध्वस्तकराचार प्राणरक्षणक्रमः प्रमाणं प्राणनिलय प्राणदिक्पाणजीवनः तत्त्वं तत्त्वविधेयात्मा जन्ममृत्युजराजिरः ऊर्ध्वस्तस्थिरच्चार सुविदापिताङ्गः यज्ञो यज्ञामः यज्ञवृत्तव्यवृत्तव्यं यज्ञभुजप्रदासनः यज्ञां जगत्तमुख्यमन्नमन्नादेव आत्म्यो मे संजागुणिकान् सामायनः देवकीनन्दनश्रीता क्षीरपावनासनः शङ्खवृन्दगीतप्रीशाङ्करङ्गारायः तथाङ्गपाणि रक्तव्य सर्वप्रकरणायः दीर्घप्रकरणायो नमः वनमाली कदीसाङ्गी चङ्गी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षदो
वनमाली कलीसांगी चंगी चक्री चनंदकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमाली कलीसांगी चंगी चक्री चनंदकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतो ॐ नमेति इदं कीर्तने यस्य केशवस्य महात्मनः नाम्नां चलस्य दिव्यानाम् अशेषेण प्रतिकीर्तितं नित्यं यस्याभिप्रतिकीर्तेत् नाशुभं प्राप्नुयात् किञ्चित् रामं वेत्नासः एकान्तो नाम्नस्य आवानमाप्नियात्मामि प्रजातीताप्नियात्मजाः भक्तिमानसोक्ताय सुदीक्षपदमानः ततत्संवासुदेवस्य नाम्नामेव प्रतीतेत् यशसप्राप्नोति विपुलं प्रातिपादामेव च कथं श्रियमाप्नोति नवें कञ्चिदाप्नोति वेदं ते तत्सवितरे भवन्तिरोगो इमान् भवरूपरान्धः रोगादो मुच्यते रोगादो चेतनादे भयामुक्ते विदस्तु मुच्येदावन्नामलः दुर्गान्यानि सहस्राणि पुरुषोत्तमं सुगन्धानसहस्रेण नित्यं भक्तिसमुद्यः वासुदेवाश्रयोमुद्रो वासुदेवपरायणः सर्वपापविशुद्धात्मा आदिब्रह्मसनातनं सर्वासुदेवभक्तानां वचनं विपिले गतिले जन्ममृत्युजराव्याधि भयं नैको विजायते इमं सामनीयान शुद्धा भक्तिसमन्वितः उच्चेतात्मसहस्रान्ति श्रीये श्रीये नकरामाश्चर्यं नरोगोणाशुभानिधिः भवन्ति पुण्यानां भक्तानां पुरुषोत्तमे दौचन्द्राभिनक्षत्रान्तियोगोर्मोदधि वासुदेवस्य वीर्येण दशादिनवात्मः सचराचरगन्धर्वं जयगौरणाकृतं जगत्ये सेवते चन्द्राचरम् इन्द्रियाणि मम बुद्धिसत्यं वेदामामुति वासुदेवात्मान्यादो नेत्रं नेत्रमेव च सर्वाणाम् आचार परमो वर्यते आचार परमो धर्मो धर्मस्य प्रदक्षिणः विषयप्रतिरो देवा महाभूतायायः नारायणो ज्ञानं गडासङ्गं विकासिकायर्मच वेदाशास्त्राणि विज्ञानं वेदः सर्वं जनार्दनादे एको विष्णुर्भूतं भूतभूतान्येव च विलोकाम्याच्च भूतात्मानं विश्वभव्यः इमं संवदो विष्णो व्यासेन कीर्तितं वरेण्येन पुरुषस्य यप्राप्तोऽस्तान् विश्वेश्वरं देवं जगदप्रभुं देवं भजन्ति ये सुखदाक्षं गयाधिपरागमोनिधि अर्जुनोवाच पद्मवत्य विशालाक्ष पद्मनाभश्वरः भक्तानां निरतानां तारा जगन्नाथः श्रीभगवानुवाच मां नाम सहस्रेण सोऽधिमुच्यते पादः श्लोकमेकेन श्लोकेन श्रूयेण संशयः तदेव संशयो नम इति व्यासोवाच वासनात् वासुदेवस्य भोजिनं भुवनत्रयं सर्वकोशनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नम इति पार्वती उवाच तेनोपायेन लघुना विष्णोर्नाम सहस्रकं पण्डिते पण्डिते नित्यं श्रोतुमिच्छादं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानने ॐ नमे इति ब्रह्मोवाच नमोऽस्मन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोसभागवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिपदारिणे नमः श्रीसहस्रकोटिपदारिणे ॐ नम इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पात्रोत्तरः तत्र श्रीविजयो बोधिशर्माधिपतिः श्रीभगवानुवाच अनन्यासिद्धियन्तो मां येन समर्यामहे वेदां विद्यानि युक्तानां योगक्षेमं वदाम्यहम्
परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णाः सुधिकाकवीराः वर्तमानाः सङ्गीतनारायणसप्तमार्तं विमुक्तसुखा सुखिनो भवन्तु आर्ताविषण्णाः सुधिकाकवीराः घोरेक्षिवासि वर्तमानाः सङ्गीतनारायणसप्तमार्तं विमुक्तसुखा सुखिनो भवन्तु आर्ताविषण्णाः सुधिकाकवीराः घोरेक्षिवासि वर्तमानाः सङ्गीतनारायणसप्तमार्तं विमुक्तसुखा सुखिनो भवन्तु मनुष्येन्द्रवर्भाभूत्या तन्मापापकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।